सहस्रं चतुर्थस्तबकम्। अमृतांशुबिम्बसारात् भूयोऽपि विनिर्गतो भृशं सूक्ष्मः सारो गौरीवदनात् दरहासो हरतु दुःखजालं नः। कुलकुण्डे प्रणुवन्ति चेतन्ति हृदि समस्तजन्तूनां मूर्धनि विचिन्तयन्ति मृत्युञ्जयमहिषि विजयते भवति। तेजो जलान्नसारैस्त्रयोणवो मूलहृदये मस्तेषु पाकात्ते निष्पन्नास्त्रैलोक्यव्यापिके मम्बदेहवताम्। पूर्णे शरीरशिल्पे द्वारेण ब्रह्मरन्ध्रसङ्गेन नाडीपथेन गत्वा तैजसमणुमाविशस्य मेयबले। अंशेनाविश्यादो यासि पुनस्त्वं ततश्च निर्यासि मार्गाभ्यां द्वाभ्यां त्वं नाड्याः पश्चात्तु पुरश्च सिद्धाभ्याम्। यातायातविहारे मातस्तस्मिन् भवत्युपाधिस्ते आरभ्य मस्तकलस्तम् आमूलाधारमस्ति पञ्जरिका। नृतनषु विहरन्तीं त्वाम्बुपाधिवीणाकृतेर्जगन्मातः सादृश्यात् कुण्डलिनीं परोक्षवादः प्रियाः प्रभाषन्ते। नभसशीर्षद्वारा प्रवहन्तीं य इह विग्रहे शक्तिम् अनुसन्धधाति नित्यं कृतिनस्तस्येतरैरलं योगैः। सर्वेषु विशसि तुल्यं निर्गच्छसि तुल्यमम्भभुवनानां ज्ञाते चेदसि शक्त्यै न ज्ञाचेद्भवस्यहङ्कृत्यै। अवतरणं ध्यातं चेत् आरोहणमद्भुतं भवेत् शक्तेः यस्मिन् इदं शरीरं भवति महद्वैद्युताग्निर्यन्त्रमिव। आरोहणमध्यातृषु हृदये अहङ्कारमात्रनिष्पत्यै तदनु शरीरम् इदं स्यात् सुखाय दुःखाय वा यथा भोगम्। या व्यक्तिता जनिमताम् अहङ्कृति सकलभेदधी भूमिः पृथगिव तवाम्बिके सा सत्तैवोपाधि संशयाद्भान्ति। एतामाहुरविद्यां बीजं संसारवृक्षराजस्य सर्वरसफलयुतस्य प्रारब्धजलेन देवि दोहदिनः। व्यक्तित्वार्पकदेहे निम्ने कुल्येव जनिमतां मातः प्रवहत्यनारतं ते शक्तिचित्राणि देवि तन्वाना। सारमपामनुभूतं हृदयस्थं सूरयो विदुश्चित्तं श्रेष्ठं प्राणं केचन पञ्चानिलमूलभूतमाहुरिमम्। मन एव चित्तसङ्गं व्यवहरतां विभजनानभिज्ञानां कविलोकव्यवहारस्तधीनस्त्वधीर्भवत्यन्या। तदनाहतस्य विलसत् दक्षिणतो दहरनामकगुहायां चित्तं कुलकुण्डाते काप्यनुगृह्णाति देवि रश्मिकला। चित्तमनुश्लिष्टं ते कलयाङ्गुष्ठप्रमाणमिव भासा दर्पणममलब्रह्म प्रतिबिम्बाकर्षकं शिवे भवति। अन्तरमावर्ताभं प्रतिबिम्बमकायम् एतदीशस्य अङ्गुष्ठाभं प्राहुर्मानेनोपाधिचैत्थभासस्ते।
दम्पत्योर्मां रूपप्रतिबिम्बौ चक्षुषो शिवे भवतः कुलकुण्डे हृदये चाप्यरूपयोरेव कश्चिदुल्लासः चित्तं मणियो वित्तं यैदं मूल्ये प्रपञ्चतोऽप्यधिकं हृदयगुहायां निहितं जानीते स विजहाति बहिराशाः अप्राप्तमूर्धानं हृदयात् सम्प्रस्थिता धृता नाढ्या त्वदृचिरुक्ता बुद्धि त्वयि निष्ठा भवति देवि तन्निष्ठा अन्नमयाणुं प्राप्तं धीज्योतिश्चन्द्रमार्कमिव तेजः परिभाष्यते महेश्वरी मन इति सङ्कल्पसम्भवस्ताम् सङ्कल्पे सङ्कल्पे चिच्छक्ति मनसि विस्फुरन्ति त्वां यवुपासस्ते जनस्ते गृह्णाति महेशवल्लभे चरणम् आधारचक्रशयने ममेह निद्रां विहाय विचलन्तीं गीतययेताः परमाम् उपतिष्ठन्तां जगद्विभोः कान्ताम् इति श्री भगवान् महर्षि रमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृत उमासहस्रे चतुर्दशस्तबकः।